ओम श्री महागणाधिपतये नमः। भगवते श्री शाम्ब सदाशिवाय नमः। अथ ध्यानम्। व्यक्ताव्यक्तगुणोत्तरं सुवदनं षट्त्रिंशतत्वाधिकम् तस्मादुत्तरतत्त्वमक्षयमिति ध्येयं सदा योगिभिः। वन्दे तामसवर्जितेन मनसा सूक्ष्मातिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममाहमजानि गर्भधामा त्वमजासि गर्भधामा गायत्री तिष्ठुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तृष्णिः ककुप्शोचिभिः शम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचिभिः शम्यन्तु त्वा सहस्तोमाः सच्छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वीखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदयति दैवं ततो सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीक्षिणो यज्ञे कृण्वन्ति विदधे क्षुधिराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मै सिद्धगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यानि नीयतेभिः सुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा अत्यतिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्येनातिरुहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं व्यग्रामत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चतपसा भूमिमतो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं बृहदाज्यं पशुषा सक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचः सामानि जगिरे छन्दागुंषि जगिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केतु भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च जे यत्पुरुषं व्यददुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरु तदशैद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दशः श्रोत्रा तथा लोकाम् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधस्त्रिः सप्त
सप्तसमिदः कृताः देवा यज्ञं तन्वाना अवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाति हनाकं महिमानः सजन्त यत्र पूर्वे साद्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास् विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमिति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी शपत्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विना व्यात्तं इषणन्निघाणां मयि घाण सर्वलोकं मयि घाण हरिः ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममाहं जानि गर्भधामा त्वमजासि गर्भधामा गायत्री तिष्ठुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तृष्णिः ककुप्शोचिभिः शम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचिभिः शम्यन्तु त्वा सहस्तोमाः षच्छन्दश आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवं ततो सुप्तश तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीक्षिणो यज्ञे कृण्वन्ति विदधे क्षुधिराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मै सिद्धगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यानेनीयतेभिः सुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा अत्यतिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्येनातिरुहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं व्यक्रामत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चतपसा भूमिमतो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं बृहदाज्यं पशुषा सक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचः सामानि जगिरे छन्दागुंषि जगिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केतु भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुषं व्यददुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरु तदशद्वैश्यः
पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दशः श्रोत्रा तथा लोकाम् अकल्पयन्न चत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्मैद्मः शरद्भविः सप्तास्यासन् परिधस्त्रिः सप्तसमिधः कृताः देवा यज्ञन्तन्वाना अवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाति हनाकं महिमानः सजन्त यत्र पूर्वे साद्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास् विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी शपत्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनाभ्यात्तम् इषणन्निघाणामुं मयिघाण सर्वलोकं मयिघाण हरिः ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममाहं जानि गर्भधमा त्वमजासि गर्भधाम्मा गायत्री तिष्ठुजगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिहा ककुप्शोचिभिः शम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचिभिः शम्यन्तु त्वा सहस्तोमाः षच्छन्दश आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदयति दैवं ततो सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीक्षिणो यज्ञे कृण्वन्ति विदधे क्षुधिराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मै सिद्धगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यानि नीयतेभिः सुभिर्वाजिन इव प्रतिष्ठं यदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा अत्यतिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्येनातिरुहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं व्यक्रामत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चतपसा भूमिमतो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं बृहदाज्यं पशोषा सक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचः सामानि जगिरे छन्दागुंसि जगिरे तस्माद्यजुस्माद्दज
अजायत तस्माद्दस्वा अजायन्त जे केतु भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जी यत्पुरुखं व्यददुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमुरुपाद उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदशैद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दशः श्रोत्रा तथा लोकाम् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्मैद्मः शरद्भविः सप्तास्यासन् परिधस्त्रिः सप्तसमिधः कृताः देवा यज्ञन्तन्वाना अवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाति हनाकं महिमानः सजन्त यत्र पूर्वे साद्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास् विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मयै रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी शपत्यां बहोरात्रि पार्श्वे नक्षत्राणि रूपमशिनाभ्यात्तम् इषणन्निघाणामुम्मैघाण सर्वलोकं मैघाण हरिः ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममाहं जानि गर्भधामा त्वमजासि गर्भधामा गायत्री तिष्ठुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिः कक्षोचिभिः शम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचिभिः शम्यन्तु त्वा सहस्तोमाः सच्छन्दश आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवं तदुषुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीक्षिणो यज्ञे कृण्वन्ति विदधे क्षुधिराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मै सिद्धगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्या नीयते भीषुभिर्वाजिन इव प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा अत्यतिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्येनातिरुहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैत्पुरुषः
पादोषेह भवत्पुनः ततो भिक्खं व्यग्रामत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अत्यर्चतपसा भूमिमतो पुरः तस्माद्दज्ञा सर्वभूतः संभृतं बृहदाज्यं पशुसा सक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्दज्ञा सर्वभूतरिचः सामानि जग्गिरे छन्दागुंषि जग्गिरे तस्माद्यजुषस्माद्दजायत तस्माद्दस्वा अजायन्त जे केतु भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुखं व्यददुः कतिधाभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहुः किमुरुपाद उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदशैद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दशः श्रोत्रा तथा लोकाम् अकल्पयन्न यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैद्मः शरद्भविः सप्तास्यासन् परिधस्त्रिः सप्तसमिदः कृताः देवा यज्ञन्तन्वाना अवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नातिहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमिति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मयै रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी शपत्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमशिना व्यात्तम् इषणन्निघाणामुं मयि घाण सर्वलोकं मयि घाण हरिः ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममाहं जानि गर्भधामा त्वमजासि गर्भधामा गायत्री तिष्ठुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिः ककुप्शोचिभिः शम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचिभिः शम्यन्तु त्वा सहस्तोमाः सच्छन्दश आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदयति दैवं तदुषुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीक्षिणो यज्ञे कृण्वन्ति विदधे क्षुधिराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मै सिद्धगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्या नीयते सुभिर्वाजिन इव प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु
हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा अत्यतिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो जदन्येनातिरुहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं व्यक्रामत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चतपसा भूमिमतो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं बृहदाज्यं पशोसा सक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचः सामानि जगिरे छन्दागुंषि जगिरे तस्माद्यजुषस्माद्दजायत तस्माद्दस्वा अजायन्त जे केतु भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुषं व्यददुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमुरुपाद उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरु तदशैद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दशः श्रोत्रा तथा लोकाम् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्मैद्मः शरद्भविः सप्ताशासन् परिधस्त्रिः सप्तसमिधः कृताः देवा यज्ञन्तन्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नातिहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मयै रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी शपत्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमशिनाभ्यात्तम् इषणन्निघाणा मुम्मैघाणा सर्वलोकं मैघाणा हरिः ॐ